ओम सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अस्तु विजया भगिनी आरम्भं कुर्वन्तु। अस्तु महोदय। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। पदविभागः। मयि आसक्तमनाः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत् शृणु। यथा यदा न यथा। यथा क्रियापदं शृणु। कः शृणु? त्वं शृणु, पार्थ शृणु। किं शृणु? तत् शृणु। तत् कीदृशं? तत् समग्रं शृणु। द्वितीयं क्रियापदं यथा ज्ञास्यसि। कः यथा ज्ञास्यसि? त्वं यथा ज्ञास्यसि। त्वं कं ज्ञास्यसि? त्वं मां यथा ज्ञास्यसि। त्वं कथं ज्ञास्यसि? त्वं मयि आसक्तमनाः सन् पुनः कथं ज्ञास्यसि? त्वं योगं युञ्जन् स्तः पुनः कथं ज्ञास्यसि? मदाश्रयः भव पुनः कथं ज्ञास्यसि? असंशयं समग्रं यथा ज्ञास्यसि। अन्वयः। न भगिनी, असंशयं समग्रं माम् तत् द्वितीयविभक्तिरूपं खलु। असंशयं समग्रं मां यथा ज्ञास्यसि। तत्र माम् इति पदस्य विशेषणरूपम् अस्ति समग्रम् अपि च असंशयम्। तत्र प्रथमविभक्तिरूपं न। मय्यासक्ताः योगं युञ्जन् मदाश्रयः तथैव कर्तृपदम्। कर्मपदम् असंशयं समग्रं माम्। अस्तु महोदय। अन्वयः। हे पार्थ, मयि आसक्तमनाः योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत् शृणु। तात्पर्यं श्रीकृष्णः अर्जुनं वदति, हे पार्थ, त्वं मयि पार्थ था भगिनी धान पार्दान पार्थ। हे पार्थ, त्वं मयि लग्नमनः भव मम आश्रयं स्वीकुरु योगं च कुरु एवं कृत्वा मां संशयं विना पूर्णं च येन प्रकारेण ज्ञास्यसि तत् शृणु। संशयं विना अस्तु। तथैव तत्रापि कथं दत्तम् अत्र?
पार्था मयि एव मनः निवेश्य माम् एव आश्रयन् समाधिं च कुर्वन् तत्सर्वं निस्संशयं ज्ञातुम् अर्हसि यदहं कथयामि। अस्तु। एवं प्रकारेण ज्ञानयोगस्य आरम्भः अस्ति। ज्ञानविज्ञानयोगस्य, ज्ञानयोगः न ज्ञानविज्ञानयोगस्य। ज्ञानयोगी। अत्र ज्ञानं किं विज्ञानं किम् इति अनन्तरं दत्तमस्ति, पश्यामः तदपि। अस्तु। मयि आसक्तमनाः योगं युञ्जन्, मयि आसक्तमनाः इत्युक्ते उत्सुकः भूत्वा ज्ञानमार्गेण योगं युञ्जन् इत्युक्ते तत्र पूर्वं ध्यानयोगस्य विषयम् उक्तवान्, अतः प्रायः अत्र ध्यानयोगम् इति वयं स्वीकुर्मः। मदाश्रयः प्रायः तत्र भक्तिभावं प्रदर्शयति इति अहं चिन्तयामि। मदाश्रयः तत्र किं भवति, शरणागतिः भूत्वा एवं प्रकारेण अत्र ज्ञास्यसि इति अपि तत्र पदम् अस्ति चेत् तत्र निश्चयेन ज्ञानमार्गस्य विषयम् एव तत्र निश्चयेन उक्तमस्ति। अस्तु, अग्रे। ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयः भूयोऽन्यत् यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। अस्तु महोदय। ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयन्यत् ज्ञातव्यमवशिष्यते। ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयान्यत् ज्ञातव्यमवशिष्यते। यज्ञात्वा नेह भूयोऽन्यत्, पुनः वदतु भगिनि। यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। पदविभागः। ज्ञानं ते अहं सविज्ञानम् इदम् अशेषतः यत् ज्ञात्वा न इह भूयः अन्यत् ज्ञातव्यम् अवशिष्यते। वक्ष्यामि अपि। वक्ष्यामि न अवशिष्यते क्रियापदम्। किं न अवशिष्यते? ज्ञानं न अवशिष्यते। कुत्र न अवशिष्यते? इहं ज्ञानं न अवशिष्यते। किं कृत्वा इह प्रायः ज्ञातव्यं न अवशिष्यते भगिनि। ज्ञातव्यं ज्ञानं प्रायः। अस्तु, अग्रे गच्छतु, क्षम्यताम्। किं कृत्वा यः ज्ञानं न अवशिष्यते? सविज्ञानं ज्ञात्वा यः ज्ञानं न अवशिष्यते। वक्ष्यामि द्वितीय क्रियापदं। कः वक्ष्यामि? अहं वक्ष्यामि। कृष्णः वदति अहं वक्ष्यामि। श्रीकृष्णः किं वक्ष्यति? श्रीकृष्णः इदं ज्ञानं वक्ष्यति। श्रीकृष्णः कीदृशः इदं ज्ञानं वक्ष्यति? कीदृशम्। अशेषतः इदं ज्ञानं वक्ष्यति। श्रीकृष्णः कं वक्ष्यति? श्रीकृष्णः अर्जुनं वक्ष्यति। ते पदम् अस्ति, अर्जुनं वक्ष्यति। भूयः किं न अवशिष्यते? न भगिनि, तत्र तुभ्यम् अस्ति। ते इति। ते
ते अत्र तव इति अपि दत्तं तव ज्ञानं वा तुभ्यम् अहं चिन्तयामि तत्र किन्तु अत्र तव इति दत्तं तत्र अर्जुनं एकवारं वक्षति। आम् अर्जुनमेव अर्जुनम् इति तत्र अस्ति वा द्वितीयविभक्तिरूपम् अस्ति वा न भगिनि, न महोदय। एवं चेत् कथं वयं तत्र अध्याहाररूपेण स्वीकर्तुं न शक्नुमः स्वीकर्तुं शक्नुमः किन्तु तुभ्यम् अहं वक्ष्यामि तुभ्यं ज्ञानं वक्ष्यामि तुभ्यं ज्ञानं अहम् अर्जुनं वक्ष्यामि इति अर्जुनं न वदति खलु अहं तुभ्यं वक्ष्यामि अस्तु महोदय। हम्म। भूयः किं न अवशिष्यते? श्रीकृष्णः अशेषतः इदं ज्ञानं वक्ष्यति तत् सविज्ञानं ज्ञात्वा भूयः अन्यत् ज्ञातव्यं किमपि न अवशिष्यते। पुनः एकवारं तात्पर्यं न आकांक्षा करोतु भगिनि अन्वयः करोतु अवशिष्यते किम् अवशिष्यते ज्ञानं न अवशिष्यते ज्ञानं न अवशिष्यते किं न अवशिष्यते? ज्ञानं न अवशिष्यते। कीदृशं ज्ञानं कीदृशं ज्ञानं? सविज्ञानं किं कृत्वा इह ज्ञानं एकवारं तत्र इतोपि अस्ति खलु ज्ञानम् अन्यत् ज्ञातव्यं ज्ञानं सविज्ञानं पुनः कीदृशं नो चेत् ज्ञानं सविज्ञानम् अहं चिन्तयामि अहं तत्र वक्ष्यामि प्रथमं स्वीकुर्मः वक्ष्यामि कः अहं वक्ष्यामि अहं कस्मै वक्ष्यामि तुभ्यं वक्ष्यामि अहं किं वक्ष्यामि ज्ञानं वक्ष्यामि अहं पुनः कीदृशं ज्ञानं वक्ष्यामि इदं ज्ञानं वक्ष्यामि पुनः सविज्ञानम् अहं तुभ्यं सविज्ञानम् इदं ज्ञानम् अशेषतः वक्ष्यामि प्रथमं वाक्यं द्वितीयं वाक्यमस्ति न अवशिष्यते किं न अवशिष्यते अहं चिन्तयामि ज्ञातव्यं न अवशिष्यते इतोपि ज्ञातव्यं ज्ञानं तत्र ज्ञानमपि साधु एव ज्ञानं न अवशिष्यते कीदृशं ज्ञानम् अन्यत् ज्ञातव्यं ज्ञानम् अपरज्ञानम् इतोपि अस्ति चेत् अतः एव अशेषतः इति वक्तम् अशेषतः इत्युक्ते तत्र इतोपि ज्ञातव्यं किमपि नास्ति अतः द्वितीयं वाक्यं यदि पूरयामः चेत् त्वया अन्यत् ज्ञातव्यं ज्ञानं न अवशिष्यते कुत्र इह किं कृत्वा यत् ज्ञात्वा तत्र यदि संयोजयामः चेत् अहं तुभ्यं इदं सविज्ञानं ज्ञानम् अशेषतः वक्ष्यामि यत् ज्ञात्वा इह भूयः अन्यत् किमपि ज्ञातव्यं न अन्यत् ज्ञातव्यं न अवशिष्यते इदानीं तात्पर्यं वदतु भगिनि श्रीकृष्णः कथयति
हे अर्जुन अहं तुभ्यम् एतत् तत्त्वज्ञानम् अनुभवेन सहित ज्ञानं कथयिष्यामि तत् ज्ञात्वा भूयः अत्र संसारे अपरं किमपि जानीतुं योग्यम् अवशिष्टं न भवति। किञ्चित् सुलभवाक्येन वदतु भगिनि। लघु लघु वाक्यमपि कृत्वा वक्तुं शक्यते। ज्ञानं किमस्ति, सविज्ञानं, विज्ञानं किमस्ति इति प्रथमः प्रश्नः। वयं श्रीकृष्णं कथं वयं श्रीकृष्णेन सह वयं कथं अङ्गीकुर्मः? अङ्गीकर्तव्यं न आवश्यकं। प्रश्नं करोतु। यदि प्रश्नं न पृच्छामः तत् यदि कृष्णः सम्यक् वदति वा सम्यक् न वदति वा इति कथं ज्ञातुं शक्नुमः? सः ज्ञानं विज्ञानम् इति उक्तवान्, तस्य अर्थः कः? ज्ञानं किं भवति, विज्ञानं किं भवति? ज्ञानं विज्ञानम् अनुभवपूर्वक ज्ञानं। ज्ञानं लिखित ज्ञानम् और शास्त्रज्ञानं। शास्त्रज्ञानं। शास्त्रज्ञानम् इत्युक्ते यत्किमपि वयं पठामः, भगवद्गीतायां किमपि अस्ति चेत्, वेदज्ञानम् अस्ति चेत् तत्सर्वं ज्ञानम् इति। तत्र निश्चयेन तस्य अनुकरणं कुर्मः चेत्, एवमेव पठित्वा आचरामः वा, नो चेत् अनुभवपूर्वकं जानीमः वा इति अत्र प्रश्नः भवति। यदि अनुभवपूर्वकम् इत्युक्ते यत्किमपि अहं पठामि, उदाहरणरूपेण इदानीं भगवद्गीतां पठामः, भगवद्गीताम् अनुभवपूर्वकं न पठामः चेत् व्यर्थम्। अतः रूढिप्रकारेण एवमेव रटनीयं चेत् तस्य आवश्यकता एव नास्ति, तस्य उपयोगः एव नास्ति। किं कुर्मः इत्युक्ते दैनन्दिनजीवने, अस्माकं दैनन्दिनजीवने एतस्य श्लोकस्य प्रयोजनम् अस्ति वा नास्ति वा इति अनुभवपूर्वकं जानीमः इति तत्र अर्थः। यदि वयम् अद्य पठामः भगवद्गीताम्, आगामि सप्ताहे तस्य अनुकरणं किमपि न कुर्मः, मननम् अपि न कुर्मः चेत् व्यर्थः। भगवतः वाक्, भगवतः वचनं यदस्ति तस्य निराकरणम् एव भवति तादृशव्यवहारः इति तस्य अर्थः। अतः यत्किमपि भगवान् तत्र वदति तस्य अनुकरणं मननं कृत्वा, तस्य अभ्यासं कृत्वा, आचरित्वा एव वयं प्रगतिं साधयामः। अतः ज्ञानं विज्ञानम्। इतोपि पूर्वमहम् उक्तवान्, आदिशङ्कराचार्यः विवेकचूडामणि इति ग्रन्थे वदति, न गच्छति विना पानं व्याधिः औषधशब्दतः, विना परोक्षानुभवं ब्रह्मशब्दैः न मुच्यते इति अहं पूर्वमपि उक्तवान्। यदि मम ज्वरः अस्ति चेत् औषधस्य नाम एव वदामि चेत् मम ज्वरं न गच्छति, ज्वरः न गच्छति। औषधं पिबामि, यदि औषधं पिबामि चेत् ज्वरः गच्छति। एवं प्रकारेण अहं ब्रह्मास्मि एव इति वदामि चेत् तत् ज्ञानम् एव। अहं ब्रह्मास्मि इति महावाक्यम् इति शास्त्रज्ञानं। किन्तु अहं ब्रह्मा वा न वा
इति अहं प्रयत्नमेव न कुर्मः चेत् ध्यानं न करोमि, मननं न करोमि चेत् तस्य लाभः किमपि नास्ति। अतः अहं ब्रह्मास्मि इति ज्ञानं तस्य आचरणम् अनुभवपूर्वकं आम्, अनुभवपूर्वक आम्, आ, अनुभवपूर्वक रियलैजेशन् इत्युक्ते किं भवति? अनुभवपूर्वक रियलैजेशन् यत् अस्ति तत् विज्ञानं भवति। अस्तु, अतः तत्र एकं ज्ञानं, द्वितीयं विज्ञानम् इति अहं वदामि। शेषभागं किमपि न भवति तत्र। शेषभागं यत् किमपि न ज्ञातव्यम् एव, ज्ञातुम् आवश्यकता एव नास्ति। एवं चेत् फिजिक्स् किमर्थं, केमिस्ट्री किमर्थं, इकोनामिक्स् किमर्थम् इत्युक्ते तत्र तादृशं ज्ञानम्, उत्कृष्टज्ञानं मम सांसारिकबन्धनात् विमुक्तिं दास्यति। अन्यत् अस्ति, किन्तु यदि तोलनं कुर्मः चेत् एषः एव निश्चयेन उत्कृष्टं ज्ञानम्। अस्तु, अग्रे। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। पदविभागः मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यतताम् अपि सिद्धानां कश्चित् मां वेत्ति तत्त्वतः। कश्चिन् मां वेत्ति तत्त्वतः। क्रियापदं यतति, कः यतति, यतति उपयोगं कर्तुं तत्र प्रयत्नं करोतु। मनुष्याणां सहस्रेषु कश्चित् अस्ति खलु, कश्चित् यतति। कः यतति, कश्चित् यतति। कः यतति, कश्चित् यतति। कीदृशः कश्चित् यतति? मनुष्याणां सहस्रेषु कश्चित् यतति। न तथा न, मनुष्याणाम् इति तस्य विभक्तिरूपं किम्? षष्ठी विभक्ति। षष्ठी बहुवचनं। सहस्रेषु सप्तमी। अतः भिन्नं भिन्नं करोतु। सिद्धये अपि अस्ति। यतति, कः यतति, कश्चित् यतति। कश्चित् किमर्थं यतति? सिद्धये यतति। सिद्धये यतति। सिद्धये यतति। केषु नो चेत् केषां कश्चित् अस्ति एषः? मनुष्याणाम्। केषु मनुष्याणां किमर्थं भिन्नं भिन्नं दत्तम् अहं न जानामि। तत्र किमर्थं सहस्राणां मनुष्याणाम् इति दत्तम् अहं न जानामि, किमर्थं न दत्तं, किन्तु सहस्रेषु, केषु सहस्रेषु। अस्तु महोदय। द्वितीयक्रियापदं वेत्ति। कः वेत्ति, कश्चित् वेत्ति। कं वेत्ति, कश्चित् मां वेत्ति भगवन्तं। कीदृशः कश्चित् वेत्ति, कश्चित् तत्त्वतः मां वेत्ति। पुनः कीदृशः कश्चित् वेत्ति, यततामपि सिद्धानां कश्चित् तत्त्वतः मां वेत्ति। न यतताम् इति क्रिया विभक्तिरूपं। यतताम् अपि, यतताम्। सिद्धानां, यततां, मनुष्याणां, ते सर्वे षष्ठी बहुवचनम्। अस्तु महोदय। तत्र तत्त्वतः अपि प्रथमविभक्तिरूपं नास्ति, कश्चित् एव।
वेत्ति कः वेत्ति कश्चित् वेत्ति कश्चित् कं वेत्ति मां वेत्ति कथं तत्त्वतः नो चेत् कस्मात् तत्त्वतः अहं कथम् इति स्वीकरोमि केषां सिद्धानां सिद्धानां पुनः केषां यततां कीदृशानां सिद्धानां यततां सिद्धानाम् अपि एततामपि सिद्धानां कश्चित् तत्त्वतः मां वेत्ति। हम्म अन्वयः मनुष्याणां सहस्रेषु कश्चित् सिद्धये यतति यततामपि सिद्धानां कश्चित् मां तत्त्वतः वेत्ति। तात्पर्यं सहस्रेषु मनुष्येषु कश्चित् एकः एव ज्ञानप्राप्तये अथवा आत्मसाक्षात्कारसिद्ध्यर्थं प्रयत्नं करोति। प्रयत्नं कुर्वत्सु ज्ञानिषु अथवा सिद्धेषु अपि कश्चित् विरलः एकः एव माम् अथवा ईश्वरं यथार्थरूपेण ज्ञातुं शक्नोति अथवा जानाति। सत्यम् उत्तममस्ति। ईश्वरप्राप्तिः अति दुर्लभा अस्ति। सर्वे प्रयत्ने निरताः न भवन्ति। ये च यतन्ते तेषु अपि कश्चित् एव पूर्णज्ञानं लभते। सत्यम्। अस्तु उत्तमम्। अग्रे गच्छामः। हेमन्त भगिनी। नमस्कारं महोदय। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा। भूमिरापो भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा। पदच्छेदः भूमिः आपः अनलः वायुः कं मनः बुद्धिः एव च अहङ्कारः इति इयं मे भिन्ना प्रकृतिः अष्टधा। आकांक्षा का अस्ति प्रकृतिः अस्ति। कस्य प्रकृतिः अस्ति मम मे प्रकृतिः अस्ति। इयं प्रकृतिः कतिधा भिन्ना अस्ति अष्टधा। अष्टधा प्रकृतेः के तत्त्वाः सो अष्ट भूमिः आपः अनलः अनलः वायुः कं मनः बुद्धिः अष्टहङ्कारः इति अष्टतत्त्वाः सन्ति। अन्वयः भूमिः आपः अनलः वायुः कं मनः बुद्धिः एव च अहङ्काराः इति इयं मे अष्टधा भिन्ना प्रकृतिः। तात्पर्यं श्रीकृष्ण मम मम ओके मे मम मे मम अष्ट भिन्ना प्रकृतिः। ओके। श्रीकृष्णः कथयति पृथिवी जलम् अग्निः वायुः आकाशः मनः बुद्धिः तथा च अहङ्कारः इति एते अष्टभिः प्रकारैः विभक्ता मम इयं जडा प्रकृतिः अस्ति। जडा इत्युक्ते अपर अनन्तरं परापि आगच्छति। जडा इत्युक्ते मेटीरियल् इत्युक्ते तत्र तस्य चलनं इति तस्य चैतन्यं नास्ति तस्यां अथवा ज्ञानं नास्ति। एवं वक्तुं शक्नुमः। ज्ञानं नास्ति तस्य सर्वज्ञत्वं नास्ति।
द्रष्टा अपि नास्ति। द्रष्टा द्रष्टा नास्ति, चैतन्यं नास्ति, ज्ञानम् अपि नास्ति, तादृशी जडा प्रकृतिः। जड अत्र पञ्चभूतानि सन्ति, अपि च मनः अन्तःकरणानि सन्ति। सन्ति। मनः, बुद्धिः, अहङ्कारः इति। अस्तु, यदि तत्र प्रश्नः भवति चेत् इतोपि सन्ति प्रकृत्याः भिन्नरूपाणि, प्रकृत्याः भिन्नविकाराणि, विकाराः इति वक्तुं शक्नोमि। नो चेत् प्रकृतिः विकृतिः भवति। प्रथमं किम् आगच्छति? प्रकृतितः, मूलप्रकृतितः प्रथमं महत् आगच्छति। महत् इत्युक्ते बुद्धिः एव, किन्तु कलेक्टिव्, समग्रबुद्धिः इति वक्तुं शक्नुमः। समिष्टि व्यष्टि इति अपि वदन्ति। समिष्टि इत्युक्ते एग्रिगेट्, जगत् सर्वं स्वीकुर्मः चेत् एग्रिगेट् बुद्धि इति। बुद्धिः अपि चैतन्यं नास्ति। बुद्धिः इति तत्र पश्यन्तु, बुद्धिः इति अपि जडपदार्थः एव। जडा इत्युक्ते बुद्धेः अपि ज्ञानं वा चैतन्यं वा द्रष्टारूपक रूपम् अपि नास्ति तत्र, केवलं दृश्यपदार्थम् एव बुद्धिः अपि। अतः कः पश्यति एतत् सर्वम्? आत्मा पश्यति। आत्मा इत्युक्ते ब्रह्म, परब्रह्म। परब्रह्म एव द्रष्टा, चैतन्यं, ज्ञानम् इत्यादि। मनः वा बुद्धिः वा तत् द्रष्टव्यम् एव, किन्तु द्रष्टा नास्ति। एवं प्रकारेण प्रथमं मूलप्रकृतितः महत् इति आगच्छति, उद्भवति। प्रथमविकाररूपं तद्भवति विकृतिः। महत्तः अहङ्कारः आगच्छति। अहङ्कार इत्युक्ते तत्र एग्रिगेट् बुद्धितः अहं भिन्नम् इति प्रति पदार्थं पृथक् पृथक् आगच्छति। ततः अहङ्कारः। तदनन्तरं भवन्ति तत्सर्वं पञ्चभूतानि, इन्द्रियाणि, 10 इन्द्रियाणि आगच्छन्ति। एवं प्रकारेण साङ्ख्यदर्शने 25 गुणान् प्रकटयति कपिलमहर्षिः। तत्र यदि गणनं कुर्मः चेत् प्रथमं मूलप्रकृतिः एकः, महत् द्वितीयं, प्रकृति महत्, अहङ्कारः, 5 तन्मात्राणि, तन्मात्राः 5 कति अभवन्? 8। 8 खलु प्रकृति। तदनन्तरं तदनन्तरं 10 इन्द्रियाणि, 5 कर्मेन्द्रियाणि, 5 ज्ञानेन्द्रियाणि, आहत्य 18 अभवन्। तदनन्तरं पञ्चभूतानि कति इदानीं? 23। इतोपि 2 अस्ति, तत्र पुरुषः एकः 24, प्रायः 24-25 भवति, 25 भवन्ति। प्रकृति, पुरुषः, मूलप्रकृतिः, महत्, अहङ्कारः, मनः, बुद्धिः, चित्तं। तत्र साङ्ख्यदर्शने चित्तस्य विषयं न वदति, अहं चिन्तयामि। तत्र प्रायः वदति चेत् 25 भवति। न महत् अर्थात् किं भवति महोदय? महत् एव प्रथमं प्रकृतितः आगच्छति भगिनी। तत् एग्रिगेट् बुद्धि इति, जगतः बुद्धिः इति
वयं आम्, अवगन्तुं शक्यते अस्माभिः So aggregate buddhi. aggregate एव तत् सर्वम् aggregate एव I think 24 only, right? Mahodaya? प्रायः 24 एव भगिनि Yeah. साङ्ख्यदर्शने प्रायः 24 एव किमर्थम् इत्युक्ते तत्र चित्तस्य विषयं न वदति प्रायः मनः बुद्धिः अहङ्कारः एव अन्यत्र मनः बुद्धि अहङ्कार चित्तम् इति वदन्ति 25 is there, Mahodaya. Manas and chittam same. पुरुष पुरुषः एक भगिनि पुरुषः पुरुषः प्रकृतिः प्रकृतिः एक पुरुषः महत् प्रकृति अहङ्कारः महत् अहङ्कार मनस् मनस् पंच पंच ज्ञानेन्द्रियस् पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि 15 15 पंच तन्मात्रास् पंच तन्मात्राः 20 पंच महाभूतानि पंच महाभूतानि 25 अभवन् 25 अभवन् सत्यं 10 10 20 23 25 अभवत् 25 अभवत् सत्यं अभवत् मनः बुद्धि अहङ्कार प्रकृति पुरुषः अतः तत् सर्वं प्रकृतितः आगच्छन्ति तत्र किमपि ब्रह्मरूपं तस्मिन् तेषु तासु नास्ति एव किन्तु कथं वयं ज्ञातव्यम् इत्युक्ते मम प्रकृतिः इति वदति श्रीकृष्ण भगवान् मम प्रकृतिः इत्युक्ते मम अहं ब्रह्मा अस्मि मम अधिकारे प्रकृतिः चलति प्रकृति रचना भवति अपि प्रकृति अर्थात् शक्तिः स्वीकर्तुं शक्नोति वा महोदय शक्तिः एव भगिनि धन्यवादः महोदय किन्तु अव्यक्तम् इति वदन्ति प्रकृतिः मूलप्रकृतिः अव्यक्तम् एव पुरुषः अपि अव्यक्तं विकृतिः व्यक्तं महत्तः सर्वं व्यक्तं भवति मैनिफेस्ट प्रकृति अनमैनिफेस्ट पुरुषः अनमैनिफेस्ट किन्तु पुरुषे गुणत्रयं न भवति सत्वरजस्तमो गुणानि न भवन्ति प्रकृति तस्य मूलम् एव मूलप्रकृत्यौ एव सत्वरजस्तमो गुणानि भवन्ति तत्र समतुल्यं भवति प्रकृत्यां समतोलनं भवति यदा कालस्य आरम्भः भवति तस्मिन् समये इतस्ततः भूत्वा सत्वरजस्तमोगुणानां तेषां परिवर्तनं भूत्वा सृष्टिरचना भवति एतत् भागवते अपि महोदय अस्य तत्त्वबोधः अस्ति पुस्तकम् अत्र 24 उत्पत्तिप्रकारं वक्ष्यामः उत्पत्ति सत्यं पंचमहाभूत पंच ज्ञानेन्द्रिय पंच कर्मेन्द्रिय पंच प्राण एवं मन बुद्धि चित्त अहंकार किन्तु तत्र पुरुषस्य विषयं न दत्तं खलु यथा भवती यथा उक्तवती ते सर्वे किम् उक्तवती भवती 24 उत्पत्ति 24 तत्व उत्पत्ति प्रकारम् उत्पत्ति इति प्रोडक्शन तत्र पुरुषस्य प्रोडक्शन किमपि नास्ति पुरुषः सर्वदा भवति From there only 24 is deriving. तत्र निश्चयेन 24 एव तत्र पुरुषस्य गणनस्य आवश्यकता नास्ति किन्तु अस्माकं कृते
यदि पुरुषः कः इति प्रश्नः निश्चयेन आगच्छति, अतः +1 कुर्मः चेत् 25 भवति। उत्पत्तिविषयं तु निश्चयेन सर्वं प्रकृतितः एव भवति। एवमेव चिन्तयन्तु, पुरुषः उत्पत्तिं कर्तुं समर्थः नास्ति। किमर्थम् इत्युक्ते पुरुषे सत्वरजस्तमो गुणानि न सन्ति, अतः उत्पत्तिं कर्तुं न शक्यते। प्रकृति एव उत्पत्तिं कर्तुं शक्यते। अस्तु, अग्रे। नेक्स्ट अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो एदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो एदं धार्यते जगत्। पदच्छेदः अपरा इयम् इतः तु अन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यया इदं धार्यते जगत्। हे महाबाहो विद्धि विद्धि स्वीकरोतु। विद्धि कः विद्धि? इयं प्रकृति त्वं विद्धि। त्वं विद्धि त्वं विद्धि। त्वं किं विद्धि? कां विद्धि? कां विद्धि प्रकृतिं विद्धि। प्रकृतिं कीदृशां विद्धि? पराम्। अपरां त्वं परा अस्ति खलु अत्र? तत्र अनन्तरम् आगच्छामः। तत्र किञ्चित् क्लेशः भवति, पूर्वमेव कुर्मः। नो चेत् तत्र अपरा इयं, तत्र अध्याहारस्य आवश्यकता अस्ति। अस्ति इति क्रियापदस्य अध्याहारः आवश्यकः। अपि च अस्ति इति वदामः चेत् का अस्ति? इयम् अस्ति। प्रकृति। किन्तु प्रकृतिः नास्ति तत्र। प्रकृतिः इति पदं नास्ति, किन्तु पूर्वस्मिन् श्लोके यत् अस्ति प्रकृतिः, तस्मिन् विषये अत्र वदति प्रकृतिः इयं प्रकृतिः अपरा अस्ति। प्रथमं वाक्यं। द्वितीयं वाक्यम् इतः अन्यां परां प्रकृतिं त्वं विद्धि मम। नो चेत् जीवभूतामपि। आम्, सत्यं। जीवभूताम् अन्यां परां प्रकृतिं त्वं विद्धि। माम् एव पूर्वमपि उक्तवान् माम्, इदानीमपि वदति माम्। अत्र क्रेडिट् स्वीकरोति सः। मम एव रचना, मम एव प्रकृतिः इति क्रेडिट् स्वीकरोति श्रीकृष्णः। नो चेत् तत्र माम् इति मम इति न भवति चेत् चिन्तयन्ति सर्वे, ओ प्रकृति स्वतन्त्रा इति। प्रकृति स्वतन्त्रा इति नास्ति। अतः तत्र मम इति वदति चेत् स्वतन्त्रा नास्ति, भगवतः आदीने अस्ति इति तत्र ज्ञातव्यम्। यया इदं जगद्धार्यते। तृतीयं वाक्यं धार्यते। इदं किं का इदं धार्यते, कया धार्यते? इदं धार्यते, इदं जगत् धार्यते। कया धार्यते? यया
यया प्रकृत्या कीदृशा परया नो च परया परया प्रकृत्या यया इदं जगत् धार्यते कर्मणि प्रयोगः इदानीं वदतु तात्पर्यार्थं प्रथमं भवति सारी महोदय हे अर्जुन पूर्वोक्ता अष्टदा प्रकृतिः तु तुच्छा अस्ति परन्तु एतस्याः भिन्ना मम एका अन्या श्रेष्ठा प्रकृतिः अस्ति तां जीवः इति जानीहि एषा जीवशक्तिः एव संसारस्य सर्वेषां प्राणिनां जीवनम् अस्ति अनया एव शक्त्या सर्वं जगत् चलति चेतनरूप किमस्ति तस्यार्थः एषः जडा वा न इति मम प्रश्नः परा प्रकृतिः अपरा प्रकृतिः अस्ति अपरा इति तुच्छः अस्ति परा प्रकृतिः उत्कृष्टः अस्ति किन्तु जडा अस्ति वा न वा इति जीवः जडा न महोदय कथं न प्रकृतितः आगच्छति चेत् जडा एव तत्र कन्फ्यूषन् एव मास्तु किमर्थम् केवलं चैतन्यमेव केवलम् आत्म एव चेतना वस्तु अस्ति तत्र किञ्चित् कठिनमेव तस्मिन् विषये किन्तु जीवरूपं जीवः जीवात्मा परमात्मा इति स्वीकुर्मः चेत् जीवात्मा केवलं प्रतिबिम्बम् एव तत्र उत्तम दृष्टान्तं दत्तमस्ति विवेकचूडामण्याम् अस्ति अत्रापि वदन्ति घटं जलं तद्गतमर्कबिम्बं विहाय सर्वं दिवि वीक्ष्यते अर्कः तटस्थ एतत्त्रितयावभासकः स्वयं प्रकाशो विदुषा यथा तथा तत्र घटम् अस्ति तस्यां जलम् अस्ति सूर्यः अस्ति सूर्यस्य प्रतिबिम्बं तत्र दृश्यते जले अतः घटः अस्ति जलम् अस्ति सूर्यः अस्ति प्रतिबिम्बम् अस्ति तत्र एवं दत्तं घटः इति अस्माकं देहः निश्चयेन जडपदार्थः एव जलम् इति मनः इति दत्तं जलम् इति मनः अस्माकं मनः जडपदार्थः एव सूर्यः अस्ति सूर्यस्य प्रतिबिम्बं जले अस्ति एतत् प्रतिबिम्बं किमस्ति सः जीवः कुत्र अस्ति सहजरूपं कुत्र सहजरूपं कस्य सूर्यस्य सहजरूपं सूर्यस्य अस्ति न तु प्रतिबिम्बस्य अतः सूर्यः एव नित्यचैतन्यं ज्ञानं द्रष्टा जीवः जीवे नास्ति तादृशगुणं केवलं प्रतिबिम्बम् एव अतः जीवः इति परा प्रकृतिः घटम् इत्युक्ते शरीरः मनः इत्यादि सर्वम् अपरा प्रकृतिः इति बहु उत्तमरूपेण दृष्टान्तं दत्तमस्ति अस्तु अग्रे गच्छन्तु एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयः तदा
एतद्योनीनि भूत तथा सर्वे तथा तदा वदन्ति तथा तथा एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तत् तथा तथा प्रभवः प्रलयस्तथा प्रभवः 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 प्रलयः तथा हम्म, तथा ओके हम्म। पदच्छेदः तत्र बहुवारं यदि रटनं कुर्वन्ति चेत् आगच्छति बहुवारम् अस्माकं अभ्याससमये 7 वारम् इति उक्तवन्तः पदच्छेदः एतत् योनिनि भूतानि सर्वाणि योनीनि भूतानि सर्वाणि इति उपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयः तथा कृत्स्नस्य कृत्स्नस्य कृत्स्नम् इति पदं कृत्स्नम् इत्युक्ते सम्पूर्णम् कृत्स्नस्य सम्पूर्ण आकांक्षा उपधारय कानि उपधारय भूतानि उपधारय कः उपधारय प्रथमं कर्तृपदं किम् अहं वा सः वा त्वं वा त्वम् उपधारय त्वम् उपधारय त्वम् उपधारय कानि उपधारय भूतानि भूतानि कति भूतानि सर्वाणि भूतानि कीदृशानि नो चेत् कीदृशानि भूतानि एतद्योनि अंड अस्मि अहं कः अस्मि द्वितीयं वाक्यम् अहं कः अस्मि अहं कः अस्मि अहं प्रभवः प्रलयः अस्मि सत्यं कस्य प्रभवः प्रलयः कृत्स्नस्य जगतः सो अन्वयः सर्वाणि भूतानि एतद्योनीनि इति उपधारय तथा अहं कृत्स्नस्य जगतः प्रभवः प्रलयः च तात्पर्यं हे अर्जुन त्वं सम्यक् अवगच्छ यत् संसारे सर्वे प्राणिनः एतयो द्वयोः शक्त्योः जडाचेतनयोः मेलनेन एव उत्पद्यन्ते अतः अहम् एव अस्य सम्पूर्णस्य संसारस्य आदिः अस्मि तथा अन्तःकालः अपि अस्मि सर्वं मयि एव अस्ति जडा प्रकृतिः मयि एव अस्मि सर्वं मयि एव अस्ति इति अत्र न दत्तं किन्तु अस्तु जड प्रकृति जस्ट सरल जड प्रकृतिः अपरा शरीरं निर्माति परन्तु जीव प्रकृतिः परा तस्मिन् शरीरे प्राणशक्तिं ददाति एते द्वे अपि प्रकृति श्रीकृष्णस्य एव शक्ति पूर्वस्मिन् श्लोके पूर्वयोः श्लोकयोः तात्पर्यं सरल अतः सर्वे तत्र सर्वेषाम् उत्पत्तिः एतयोः एव भवति इति अपि च अहं परमात्मा एव एतस्य जगतः सम्पूर्णजगतः सृष्टिं रचयामि अपि च प्रलयम् अपि इति अस्तु धन्यवादः अग्रे उमा भगिनी मत्तः परतरं नान्यत् किञ्चित् अस्ति धनञ्जय
मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव मत्तः परतरं नान्यत् किञ्चित् अस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव मत्तः परतरं न अन्यत् किञ्चित् अस्ति धनञ्जय मयि सर्वमिदं प्रोतं सर्वम् इदं प्रोतं सूत्रे मणिगणा इव नास्ति इति स्वीकुर्मः चेत् कः नास्ति अन्यत् नास्ति कं नास्ति परतरं नास्ति कस्मात् नास्ति मत्तः द्वितीय क्रियापदं प्रोतम् इति स्वीकुर्मः चेत् कुत्र प्रोतं मयि प्रोतं कं प्रोतं सर्वं कथं प्रोतम् इदं कुत्र किम् इव सूत्रे मणिगणा इव तात्पर्यं धनञ्जय मदपेक्षया अन्यत् वस्तु किमपि उत्कृष्टतरं नास्ति एतत् सर्वं तन्तौ मणि समूहाः इव मयि योजितम् तत्र गीतामकरन्दपुस्तके एकं विवरणमस्ति तत्र मणीनां समाहारः अस्ति किन्तु तत्र वयं किं पश्यामः केवलं मणिः एव पश्यामः न तु तत्र सूत्रं न पश्यामः विवेकद्रष्टा यः भवति सः अवगच्छति मणिः तत्र मूलं नास्ति तत्र सूत्रम् एव इति किन्तु सूत्रं तम् अन्यजनाः द्रष्टुं न शक्नुवन्ति नो चेत् तेषाम् अवगमनम् अपि तत्र न भवति अतः सूत्रं न भवति चेत् मणीनां समाहारः भवितुं न अर्हति अतः तत्र तात्पर्यार्थम् एवम् अग्रे रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दस्के पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु रसः अहम् अप्सु कौन्तेय प्रभा अस्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु अस्मि कः अस्मि अहम् अस्मि केषु अस्मि आप्सु अस्मि आप्सु कथं ओके अप्सु अस्मि अप्सु कीदृशम् अस्मि रसः इव अस्मि कीदृशः अस्मि रसः अस्मि पुनः कयोः का अस्मि शशि सूर्ययोः प्रभा अस्मि पुनः केषु कीदृशः अस्मि सर्ववेदेषु प्रणवः अस्मि पुनः केषु कीदृशम् अस्मि के शब्दः निषु पौरुषम् अस्मि च अस्तु तात्पर्यं कौन्तेय अहम् उदकेषु माधुर्यं चन्द्रसूर्ययोः कान्तिः सर्ववेदेषु ओंकारः आकाशे ध्वनिः मानवेषु पुरुषत्वं च अस्मि पौरुषम् अस्मि अस्तु अग्रे कृपया भवान् करोतु महोदय पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु पुण्यः गन्धः पृथिव्यां च तेजः च अस्मि विभावसौ
जीवनं सर्वभूतेषु तपः च अस्मि तपस्विषु एवं प्रकारेण पूर्वं यथा कृतवन्तः अहं पुण्यः पृथिव्याम् अहं पुण्यः गन्धः अस्मि अहं विभावसौ तेजः च अस्मि अहं सर्वभूतेषु जीवनम् अस्मि अहं तपस्विषु तपः अस्मि तत्र सेल्फ एक्सप्लेनेटरी एव अतः अग्रे गच्छामः बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिः बुद्धिमतामस्मि तेजः तेजस्विनाम् अहम् अत्र विद्धि त्वं कं विद्धि मां विद्धि कीदृशं मां विद्धि बीजम् इति विद्धि बीजम् इति विद्धि कीदृशं बीजं सनातनं बीजं त्वं मां सर्वभूतानां सनातनं बीजम् इति विद्धि पुनः अहं बुद्धिमतां बुद्धिः अस्मि अहं तेजस्विनां तेजः अस्मि अत्र प्रथमवाक्यस्य विवरणमेव तत्र आवश्यकम् तत्र सनातनम् इति पदस्य उपयोगमस्ति यत्र कुत्रापि वयं शास्त्रेषु सनातनधर्मम् इति कुत्रापि न पश्यामः तादृशं पदं नास्ति कुत्रापि सनातनधर्मम् इति एवं प्रकारेण न भवति किन्तु बहुत्र एषः धर्मः सनातनः एवं प्रकारेण पश्यामः अहं गरुडपुराणे अपि दृष्टवान् भगवद्गीतायामपि दृष्टवान् एषः धर्मः सनातनः इति दत्तम् एवं प्रकारेण अत्र अपि सनातनम् इति पदम् अस्ति किन्तु सनातनम् इति कुत्र उपयोगं साधु भवति अहं चिन्तयामि यत्र तस्य उपयोगं निश्शङ्कया एव कर्तुं शक्यते तत्र एव इति अहं चिन्तयामि अस्माकं वेदान्तज्ञाने किमपि वस्तु अस्ति वा तस्य अस्तित्वं सर्वदा भवति पूर्वं वा वर्तमानं वा भविष्यकाले वा यदा कदापि यदि भवति चेत् एव सनातनम् इति अपि च तस्य परिवर्तनम् अपि न साध्यम् तस्य आदि अन्तम् एतादृशम् अपि न साध्यम् एवं चेत् किमस्ति तादृशं वस्तु सत् एव नो चेत् ब्रह्मा एव नो चेत् आत्मा इति अतः सनातनम् इति यत्र कुत्रापि भवति चेत् तस्य उपयोगः आत्मविषये एव समीचीनं भवति इति अहं चिन्तयामि केचन वदन्ति सनातनधर्म इत्युक्ते यत् पुरातनसमयतः आगच्छति सः सनातनधर्मः इति केचन वदन्ति अस्तु किन्तु पुरातनकाले अस्ति अतः सनातनम् इति वदामः चेत् पुराणकालः इत्युक्ते कदा
पुरातनकाल इत्युक्ते त्रेतायुगं वा द्वापरयुगं वा कदा? वेदज्ञानस्य पूर्वं वा, वेदज्ञानात् पूर्वं वा, वेदज्ञानस्य अनन्तरं वा? तादृशम् अपि यदि वयं पश्यामः चेत् सनातनपदस्य उपयोगं तत्रापि साधु नास्ति इति एव मम चिन्तनम्। सत्यं यदा यदा पूर्वजनाः अस्माकं ऋषयः यत्किमपि उक्तवन्तः सः एव सनातनः इति वदामः चेत् अस्तु समीचीनमेव, किन्तु तेषां कुतः आगतं तादृशं सनातनज्ञानं? सनातनज्ञानं ते द्रष्टाः अभवन्, तेषां योग साधनं कृत्वा एव तादृशं सनातनं ज्ञानम् आगतम्। एवं चेत् सनातनं पूर्वमपि आसीत्। अतः सनातनम् इत्युक्ते आत्मज्ञानम्। आत्म यत्किमपि अस्ति सः एव सनातनः, नो चेत् तत् एव सनातनम् इति। अतः तत्रापि यदि पश्यामः, मां बीजम् इति विद्धि, किन्तु कीदृशं बीजं? सनातनं। बीजम् इत्युक्ते अस्मासु आत्मा एव बीजं खलु, नो चेत् जीवात्मा एव बीजम्। बीजं यत्किमपि अस्ति तत्र आत्मवस्तु अस्ति, सत्यम् एव वस्तु, सत्यवस्तु अस्ति। अतः ब्रह्म, परब्रह्म, आत्मा, पुरुषः इत्यादि नामानि यदि उपयुज्यामहे सनातनम् इति वदामः। अतः सर्वभूतानाम् अहम् एव अस्मि, किन्तु अहं कः? अहं सनातनः। अहं सनातनः अस्मि, सर्वेषां भूतानाम् अस्मि। एवं चेत् सर्वभूतानाम् अस्तित्वं किं? सनातनम् एव खलु। अतः सर्वभूतानि अपि सनातनानि। अहं वा हेमन्ता भगिनी वा एते वयं सर्वे अपि सनातनाः एव इति तात्पर्यार्थम् आगच्छति। वयं सर्वे आत्मस्वरूपाः। अतः सनातनधर्मम् इत्युक्ते आत्मधर्मम्। वयं सर्वे आत्मज्ञानं यदि साधयामः चेत् सनातनधर्मं सम्यक् अवगच्छामः इति तस्य तात्पर्यार्थः भवति। अनन्तरं बुद्धिः बुद्धिमतामस्मि, तेजः तेजस्विनामहं, तत्र किमपि नूतनविषयं तत्र नास्ति। इतोपि बलं बलवतां चाहं कामरागविवर्जितं, धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। अत्र किञ्चित् अवधानं कुर्मः। बलं बलवतां च अहं कामरागविवर्जितं। बलमस्मि केषां? बलवतां, बलशालिनाम् अहं बलमस्मि, किन्तु कीदृशं बलमस्मि? यदि बलशाली अस्ति चेत् बहु गर्वम् आगच्छति। अहमिच्छामि, अहं पूर्णं राज्यम् अहमेव पालयामि, सर्वमहमेव अनुभवामि, एतादृशं भवति चेत् तादृशं बलं नास्ति। अतः अत्र कामरागविवर्जितं बलम् आवश्यकम्। कामं नास्ति, रागद्वेषम् इत्यादि अपि नास्ति, तादृशं बलम् अस्मि अहं। पुनः भूतेषु धर्माविरुद्धः कामः अस्मि, तत्रापि धर्मः अस्मि। कीदृशः धर्मः अस्मि? विरुद्धकामः नास्ति तत्र। विरुद्धकामः नास्ति चेत्, नो चेत् अविरुद्धकामः अस्ति। अविरुद्धकामः अस्ति, तत्र कामः अस्ति चेत् अपि
धर्म प्रकारम एव धर्मम् अनुसृत्य एव कामम् अस्ति अस्माकं पुरुषार्थ विषये ज्ञानम् अस्ति चेत् धर्मः अर्थः कामः मोक्षः इत्यादि वयं जानीमः धर्म अनुगुणेन कामः भवति चेत् बहु समीचीनं धर्म अनुगुणेन अर्थः भवति चेत् बहु समीचीनं तादृश व्यवहारं भवति चेतेव मोक्षं साधयितुं शक्नुमः अतः तादृशः अपि अस्मि अहं भूतेषु इति तत्र अर्थः इतोपि 12 श्लोकं पठित्वा स्थगयामः ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि एषः किञ्चित् कठिनं भवति पश्यामः ये च एव सात्विकाः भावाः राजसाः तामसाः च ये मत्तः एव एति तान् विद्धि न तु अहं तेषु अस्मि इति अध्याहारः ते मयि सन्ति अपि अध्याहारः ये सन्ति ये सात्विकाः भावाः सन्ति ये राजसाः भावाः सन्ति ये तामसाः भावाः सन्ति ये सर्वे कुतः एति मत्तः एति मत्तः इत्युक्ते प्रकृतितः खलु वस्तुतः प्रकृतितः एव आगच्छन्ति किन्तु मत्तः इति वदति एवं वदति चेत् सर्वं ब्रह्मतः एव आगच्छति इति अर्थः तत्र स्वीकुर्मः प्रकृति अपि ब्रह्मतः एव आगच्छति इति वस्तुतः ब्रह्म निर्विकारी खलु ब्रह्म निर्विकारं विकारं नास्ति विकारम् इत्युक्ते परिवर्तनशीलः नास्ति परिवर्तनशीलः कथा भवति परिवर्तनं यथा भवति यथा सत्वरजस्तमो गुणाः भवन्ति तथा एव परिवर्तनं भवति किन्तु ब्रह्म परिवर्तनशीलं नास्ति एवमस्ति चेत् मत्तः एति इति वदति अतः तदनन्तरं वदति अहं तेषु न अस्मि अहं तेषु न अस्मि ते मयि सन्ति इति तत्र किञ्चित् भिन्नं अर्थं ददाति प्रायः सुलभ अर्थम् एवं अधिकारं कुत्र इति मम सर्वं मयि अस्ति चेत् तस्य अर्थः सर्वं मम अधिकारे सन्ति सर्वं मम अधिकारे अस्ति किन्तु अहं सर्वेषु अस्मि इति वदामः चेत् तेषाम् अधिकारे ब्रह्म अस्ति वा न इति अर्थः तत्र अतः सर्वम् एवं चिन्तयन्तु घटः जलं प्रतिबिम्बं सूर्यः कुतः घटम् आगतं कुतः जलम् आगतं कुतः प्रतिबिम्बम् आगतं सूर्यतः नास्ति दृष्टान्तम् एव चिन्तयन्तु कृपया नो चेत् सूर्यस्य स्थाने ब्रह्मा इति चिन्तयन्तु किन्तु घटे किमपि घटतः सूर्यः न आगतं जलतः सूर्यः न आगतं प्रतिबिम्बतः सूर्यः निश्चयेन न आगतम् अतः अत्र रेसिप्रोसिटी नास्ति वन वे ट्राफिक एव अस्ति इति तत्र द्रष्टव्यम्
अतः सत्त्वरजस्तमो गुणानां प्रकटनं सर्वं प्रकृतितः भवति। प्रकृति तु ब्रह्मणः मायारूपं शक्तिरूपम् एव। अतः अधिकारं सर्वं ब्रह्मणि अस्ति, किन्तु जगति ब्रह्मणः उपरि किमपि अधिकारं नास्ति। तादृशं यदि वयं अवगच्छामः चेत् पर्याप्तम् इति अहं चिन्तयामि। अस्तु, स्थगयामः। महोदय अद्य किञ्चित् कठिनम् आसीत् वा? स्वारस्यमेव भवति। It was interesting actually. निश्चयेन इण्ट्रेस्टिङ्ग् एव। किञ्चित् इतोपि अधिकम् अभ्यासं यदि कुर्मः चेत् वरम्। अस्तु, एवं चेत् कति श्लोकाः सन्ति 7म अध्याये? वा? एवं चेत् आगामी कक्षायां सर्वं न पठितुं शक्नुमः। 18 भवन्ति। अतः एवं कुर्मः, यावत् शक्यं कुर्मः। यत्किमपि शेषं भवति 8म अध्यायेन सह वयं कुर्मः। अस्तु अस्तु महोदय। के आगतवन्तः रविवासरे? कोऽपि अहं क्षम्यताम्, अहं कमपि न ज्ञातवान्। प्रिया भगिनी भवती आगतवती वा? विजया भगिनी, विजया भगिनी भवती मया सह तत्र होमसमये आसीत् वा? न भवती न प्रायः। अहं पारायणमेव करोमि। पारायणसमये आसीत् वा? अस्तु, क्षम्यताम्। अहं पूर्वं कदापि भवतां न दृष्टवान्, अतः अहं भवान् अभिवादितवती, परन्तु भवान् अहं कथं जानामि भवती इति? अत्र वर्चुवली दृष्टवान्, किन्तु यदि परिचयं न करोति चेत् कथं ज्ञातुं शक्नोमि? अस्तु, बहु समीचीनम् आसीत् रविवासरे। बहु समीचीनम्। अस्तु, मिलामः आगामी बुधवासरे अत्र अस्मि। गुरुवासरे भारतं गच्छामि, बुधवासरे अस्मि। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। धन्यवादः। नमस्कारः।